हरिः श्रीगंगाधर्यै नमो नमः। ध्यानं समर्पयामि ध्यानान्ते पादयोपाद्यं हस्तयोर्घं मुखे आचमनीयं जलं समर्पयामि। ओम केशवाय नमः। ओम नारायणाय नमः। ओम माधवाय नमः। हस्तोपक्षलनम् ओम गोविन्दाय नमो नमः। अपवित्रः पवित्रो वा सर्वावस्थागतो विवा यस्मरे पुंडरीकाक्षं सवायाभ्यन्तरशुचिः। ओम पुंडरीकाक्ष पुनातु पुनातु पुंडरीकाक्षः। यजमानवादे स्वस्तितिलकम् स्वस्तितिलकान्ते स्वस्तिवाचनम्। ओम माध्योः शान्तिरन्तरिक्षको शान्तिः पृथिवी शान्तिरापः शान्तिरुखदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः स्वमगो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेति जतो जतः समीहसे ततो नो अभयन् गुरु सन्नः कुरु प्रजाभ्यो भयान्नः पशुभ्यः सुशान्तिर्भवतु। श्रीमन्महागणाधिपतये नमः। लक्ष्मीनारायणाभ्यां नमः। उमामहेश्वराभ्यां नमः। वाणीहिरण्यगर्भाभ्यां नमः। शचीपुरन्दराभ्यां नमः। माता पितृचरणकमलेभ्यो नमः। इष्टदेवताभ्यो नमः। कुलदेवताभ्यो नमः।